संस्कृत समाराधकेभ्यः वार्तावली समीक्षकेभ्यः सहृदयं सस्वागतं समभिवन्दनम्। अहमस्मि लता। वार्तावल्याः अभिनवाङ्कमादाय समुपस्थिता एषा अहं सत्यप्रिया अपि संस्कृत संसाधकेभ्यः समादरं बद्धाञ्जलिं समर्पयामि। अस्तु दर्शकाः, अस्माकीना संस्कृत संवलिता परंपरा शुभे कार्यारंभे मंगलवचांसि शिक्षयति। लते जानामि सुभाषितोपस्थापनपरः अस्ति अत्र भवत्याः आशयः इति। वीक्षकाः ध्यानेन श्रूयन्तां माङ्गल्यं च कल्पन्तां साम्प्रतं सुभाषितद्वारा। कर्म शील गुणाः पूजा तथा जाति कुले नहीं, न जात्या न कुलेनैव श्रेष्ठत्वं प्रतिपद्यते। कर्म शील व गुण से मनुष्य जैसा पूज्य होता है वैसा जाति और कुल से नहीं, क्योंकि श्रेष्ठता तो न जाति से प्राप्त होती है और न ही कुल से। People gain respect because of their good actions, humbleness and noble qualities, and not due to their caste or community. Excellence is neither gained from caste nor community. दर्शकाः, सुभाषितद्वारा प्रस्तुतः सदाचारः तु सर्वैः अपि सदैव समाचरणीयः, नास्ति यत्र लेशमात्रमपि संशयः। सत्यं सममेव परं संसाराचार संज्ञानम् अपि संस्कृतप्रियेभ्यः सातिशयम् एव सारगर्भितस्वरूपे भवति अपेक्षितम्। संसाराचार संज्ञानार्थं तु प्रभागविशेषः एव अस्ति अस्मदीयः। वीक्षकाः, आयान्तु इदानीं प्रवाहि वार्ता प्रभागविशेषम् अत्र सश्रवणम् अवधारयन्तु। प्रधानमन्त्री नरेन्द्र मोदी अथ ऑस्ट्रेलिया देशस्य प्रधानमन्त्री एंथनी अल्बनीजी इत्येषः द्विपक्षीयाः वार्ताः विधाय द्वयोः देशयोः मध्ये सहयोगसमेधने सहमतिं प्रकटितवन्तौ। इतः पूर्वम् ऑस्ट्रेलिया प्रधानमन्त्रिणः राष्ट्रपतिभवने सैन्यसम्मानपूर्वकं स्वागतं विहितम्। दिल्ल्याः मदिरानीति भ्रष्टाचार प्रकरणे केन्द्रीयान्वेषणाभिकरणानन्तरम् इदानीं प्रवर्तन निदेशालयेन आम आदमी पार्टीति दलस्य नेता पूर्वः उपमुख्यमन्त्री च मनीष सिसोदियाः निगडितः। सः मदिरानीति नियमे परिवर्तनस्य आरोपित्वेन अस्ति। भाजपा दलेन तावत् भ्रष्टाचार प्रकरणे संलिप्तान् विरुध्य वाग्बाणाः तीव्रीकृताः। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अमृतसरे स्वर्णमन्दिर परिसरे हरमन्दिर साहब इत्यत्र शिरोनमनं कृतवती। अनन्तरं राष्ट्रपतिवर्या जलियांवालाबाग स्मारकम् उपेत्य हुतिङ्गतेभ्यः श्रद्धाञ्जलिं समर्पितवती। ततः दुर्गियानी मन्दिरं भगवन्तं वाल्मीकितीर्थस्थलं चापि गतवती। उपराष्ट्रपतिः जगदीप धनखडवर्यः स्वीयावासे डॉक्टर कर्णसिंह द्वारा लिखितं मुण्डकोपनिषद् इत्येतन्नामकं पुस्तकं विमोचितवान्। अत्रावसरे अनेके गणमान्याः जनाः उपस्थिताः आसन्। प्रसिद्धाभिनेता निर्देशकः च सतीश कौशिकः हरियाणायाः गुरुग्रामे दिवंगतः। सतीश कौशिकः स्वीयाभिनयारम्भं गतशताब्द्याः 83तमे वर्षे मासूमर् चलच्चित्रेण कृतवान् आसीत्। गतशताब्द्याः 99तमे वर्षे रामलखन चलच्चित्राय अथ 97तमे वर्षे साजन चले ससुराल इत्येतस्मै चलच्चित्राय तेन सर्वश्रेष्ठ हास्याभिनेतुः फिल्म फेयर इत्याख्यः पुरस्कारः प्राप्तः आसीत्। रामचंद्र पौडेलः सुभाष चंद्र नेम्बांग इत्येतं पराजित्य नेपाल राष्ट्रपतिरूपेण चितः जातः। रामचंद्र पौडेलः नेपाल कांग्रेस सीपीएन इत्येतत् दलद्वयं समेत्य 8 दलानां संयुतीनां 14,200 सांसदानाम् अथ 250,300 प्रान्तीय विधानसभा सदस्यानां मतदानं प्राप्तवान्।
अहमदाबादे भारत ऑस्ट्रेलिया मध्ये आयोजितां क्रिकेट निकष स्पर्धां प्रधानमन्त्री मोदी अथ ऑस्ट्रेलिया प्रधानमन्त्री एंथनी अल्बनीज इत्येषः नयनगोचरी कृतवन्तौ। अत्रान्तरे प्रधानमन्त्री मोदी ऑस्ट्रेलिया प्रधानमन्त्रिणा समं क्रीडकानां परिचयं प्राप्य क्रीडाङ्गणस्य आवर्तनमपि कृतवान्। लते प्रवाहि वार्ताभिः स्पष्टमेव तत् किं स्पष्टमिति? तदेव यत् यथा सकलमपि जगत् अत्र संरचनात्मकं समाचरितुं सन्ततं संलग्नमस्ति तथैव संस्कृत साधकाः अपि संसारे संस्कृत संसाराय सन्ति संलग्नाः इति। तत्तु सर्वथा सत्यमेव। तथाचारे सञ्चरणं स्वयमेव सनातन शास्त्रमपि अस्मान् शिक्षयति। अस्तु, मन्ये सद्यः एव समाचरितं विश्व संस्कृत सम्मेलन विषयकं वृत्तमिह प्रस्तोतुं भवती समुत्सुका अस्ति। सर्वथा समुचितं सञ्जातं भोः। दर्शकाः, मंगलूरु स्थिते श्रीनिवास विश्वविद्यालये सद्यः एव सम्पन्नः संस्कृतपरः वैश्विकः अभिनवः समागमः। एतेन एव सम्बद्धः तावत् प्रस्तूयमानः अस्ति अत्र वृत्तविशेषः। वयं सम्प्राप्ताः स्मः कर्णाटकराज्यस्य मंगलूरु नगरे, यत्र श्रीनिवास विश्वविद्यालयः स्थितः अस्ति, यत्र त्रिदिवसीयं संस्कृतसम्मेलनम् आयोज्यमानमस्ति। तावत् पश्यामः अत्र किं विधं विश्वसंस्कृतसम्मेलनम् आयोज्यमानमस्ति इति। एतस्य त्रिदिवसीय विश्वसंस्कृतसम्मेलनस्य पारम्परिकानुष्ठानपुरस्सरम् आरम्भः जातः। तावत् उद्घाटनाद्यवसरेषु समागतैः संस्कृतधुरन्धरैः श्रेष्ठसामाजिकैश्च जनैः संस्कृतस्य सवैशिष्ट्यं महत्त्वं विशेषाणां विविधानां च तथ्यानां प्रतिपादनपूर्वकम् एकैकशः विशदितम्। संस्कृतं सर्वेषां, संस्कृतं सर्वत्र, एतद् लक्ष्यं स्वीकृत्य एतादृशसम्मेलनानि भारतस्य विभिन्नभागेषु यदि भवन्ति एतादृश प्रोत्साहनं मिलति एव। Studying Sanskrit and Sanskrit Gandha, perhaps we may be able to get better things out of it, and in science and technology as well as every field of walk of life. What our history is made up of. A person who knows his history can only go ahead and create history. So it's a fantastic attempt and initiative by the Srinivasan University, I would say. तावत् ततः आगतः पत्र प्रदर्शन्यादीनां प्रस्तुतिक्रमः। बहुभ्यः वर्षेभ्यः पश्चात् विश्व संस्कृत सम्मेलनम् आयोज्यमानमस्ति भारते। तत्र विशिष्टाः प्रदर्शन्यः आयोजिताः सन्ति। अत्र नाम मन्दोदरी, तारा, सीता इत्यादिभिः नामभिः संस्थादीनां तत्र प्रकोष्ठादीनां वस्तुतः नाम धृतमस्ति अत्र, यत्र संस्कृतसम्मेलनस्य विशिष्टानि शोधपत्राणि प्रस्तूयन्ते। तर्हि आयामः, पश्यामः के नाम तत्र कानि विशिष्टानि शोधपत्राणि पठ्यन्ते इति ज्ञातुम्। अत्र प्रस्तुतिं गतानि अनेक विषय सम्बद्धानि पारम्परिकाणि आधुनिकानि अपि शोधपत्राणि। एकस्यां भाषायां तादृशी शक्तिरस्ति या सर्वाः अन्याः भाषाः भारतीयाः संयोजयितुं शक्नोति। सा अस्ति संस्कृतभाषा। यज्ञसाधनानां विशेषगुणाः तथा वैज्ञानिकदृष्ट्या यज्ञस्य कथं तत्र धूमादिकं तत्र उपयोगः, तत्र यज्ञकरणेन समाजस्य का फलश्रुतिः इत्यस्मिन् विषयेपि तत्र केचन उपन्यासाः दत्ताः आसन्। अहम् इतिहासपुराणाभ्यां वेदं समुपबृंहयेत् इत्यस्य विषयस्य शोधपत्रं प्रस्तुतवान् अस्मि। विषय वैविध्य निरूपण क्रमे अत्र आयुर्वेदस्य, योगस्य किं वा संगणक संबद्ध टङ्कणस्य अपि प्रस्तुतयः अस्माभिः दृष्टिसात् कृताः। अत्र आयुर्वेदे चरकसंहितायां नैष्ठिकी चिकित्सा इति एकः विभागः अस्ति। नैष्ठिकी चिकित्सा इति सर्वोपदानां निर्मुक्तिः, उपदा इति तृष्णाः। Sanskrit and its role in Ayurveda, especially Naishtiki Chikitsa, which is one of the very important the practice that has to be followed, was very well discussed. मैं आपके सामने पेश कर रहा हूं एक अनोखी सी कीबोर्ड। इस कीबोर्ड में एक
विन्यास है जो हमारी शिक्षा शास्त्र के अनुगुण बना दिया है, और इस विन्यास को हम हार्डवेयर के रूप में बना दिया और यूएसबी के कनेक्शन से वो छोटी छोटी कंप्यूटर या माइक्रो कंप्यूटर या डेस्कटॉप से जुड़ा सकते हैं। वही जीवन है जिसमें संतोष हो, बेचैनी ना हो, और योग भी यही सिखाता है। योग हमें हमारे दिनचर्या को और हमारे जीवन की चर्या को, जीवन को ही परम आनंद की तरफ ले जाता है। समग्रतः संस्कृत वातावरणम् अत्रत्यं विशेष प्रशंसास्पदं, तदपि विज्ञान चिकित्साद्याधुनिक विषयाणां छात्राणाम् उपस्थिति पुरस्सरम् इत्यपि जनैः सहर्षं ख्यापितम्। अत्र संस्कृत वातावरणं दृश्यते। ये संस्कृतं न जानन्ति तेपि संस्कृतविषये आसक्तिम् उत्पादयन्ति, तादृश वातावरणम् अत्र वर्तते। एतादृशरीत्या कार्यम् यदि कुर्वन्ति चेत् समग्रे विश्वे भारतस्य संस्कृति है, संस्कृतम तथा। इस प्रकार के सम्मेलन से लोगों में उत्साह की जागृति होती है, लोग आगे बढ़ते हैं, संस्कृत पढ़ते हैं। ಜ್ಞಾನ ಸುಧೆ ಎಂಬಂತಹ ಸುಧೆಯನ್ನು ಎಲ್ಲರಿಗೂ ಕೂಡ ಹಂಚಿದ್ದಾರೆ। ಈ ರೀತಿಯಾದಂತಹ ವಿಶ್ವ ಸಮ್ಮೇಳನವು ಪುನಃ ನಡೀಬೇಕು। ಈ ರೀತಿಯಾದಂತಹ ವಿಶ್ವ ಸಮ್ಮೇಳನವನ್ನು ಹಮ್ಮಿಕೊಂಡಂತಹ ಶ್ರೀನಿವಾಸ ಯೂನಿವರ್ಸಿಟಿಗೆ ನಾನು ಆಭಾರಿಯಾಗಿದ್ದೇನೆ। The best feature of this program is that the organizers have arranged to make the students of medical studies and technical studies to sit and hear and participate and interact in the whole of these sessions. So I think in this regard, this World Sanskrit Conference is a unique one. तावत् शोधार्थिन्यः दर्शिकाः अपि संस्कृतपत्रादिप्रस्तुतिविषये स्वीयोपस्थितिविषये च तोषं प्रकटयन्त्यः आलक्षिताः। साहित्यम् इदानीमपि जीवति, मोदति, स्वसिति च परममोदाय अयं तद् विषयं स्वीकृत्य अहम् अर्वाचीन साहित्यविषये पत्रप्रस्तुतिं कृतवती। अहं तन्त्रज्ञानं पठितवती अस्मि, नेदर्लाण्ड् देशे अपि पठितवती अस्मि। अत्र सम्मेलनम् आगत्य शोधपत्र प्रस्तुतिं दृष्ट्वा बहु सन्तोषः जातः। वस्तुतः संस्कृते यत् प्रसिद्धं तदेव संस्कृते इति न, अपि तु बहु किमपि अत्र इति न केवलं भारतीयाः प्रत्युत वैदेशिकाः अपि स्वविचारान् प्रकटितवन्तः। The importance of Sanskrit. Sanskrit is the mother of all language and actually is meant to be introduced and revived not only here in India but actually all over the world. So we thank very much the organizers for this conference. सर्वम् आयोजनं दृष्ट्वा अहम् अतीव प्रभावितः, अतीव हृष्टः। वस्तुतः शिक्षानीत्यनुगुणं तत्र परिष्करणपुरस्सरम् अपि अग्रे संस्कृते अन्वेषणयोग्यं सर्वम् इति श्रीनिवासविश्वविद्यालयस्य कुलपत्यादिभिः अपि प्रतिपादितम्। Outcome of this conference, we find that there should be a holistic approach and we require a separate encouragement in the education system. वस्तुतः सम्मेलनस्य साफल्यं संस्कृत वाङ्मयस्य विशालतायाः अवगमने अथ ततः किञ्चित् नूतनोपस्थाने एव निहितम् इत्यपि अत्र प्रतिपादितं गतम्। अस्मासु एकैकस्य मनसि अपि संस्कृतस्य वैशाल्यं, वाङ्मयस्य वैशाल्यं सकृत् मनसि आगतं चेत् तावता एव कार्यसिद्धिः इति चिन्तयामि। सत्सु बहुषु विशिष्ट संस्कृत समायोजनेषु संस्कृत संबद्धं विश्व संस्कृत सम्मेलनम् एतत् वस्तुतः विशेषास्पदम्। अत्र नूनं बहव्यः तत्र प्रस्तुतयः, शोधपत्र प्रस्तुतयः जाताः, तत्र विशिष्टाः प्रदर्शन्यः अपि दृष्टिं गताः। अत्र विशिष्टं सर्वं जातं संस्कृतेन सम्बद्धं। छायाङ्कनकाराभ्यां सत्यप्रकाश दुबे, श्रीनिवासाभ्यां सह नारायण दत्तमिश्रः, बेङ्गलूरु, टीडी न्यूज़। दर्शकाः एतादृशानां विशाल संस्कृत सम्मेलनानाम् आयोजनाय संस्कृत तपस्विनां विना विरामं प्रयासबलमेव भवति कारणम्। आम्, अत्र विदुषां भवति महद् योगदानम्। अस्तु, अपि जानाति भवति यत् आगामि विश्व संस्कृत सम्मेलनं कुत्र आयोजयिष्यते इति? आम्, दर्शकाः, आगामिनं विश्व संस्कृत सम्मेलनं नेपाल देशे एव आयोजितं स्यात् इति तु अहं जाने। सम्यक्।
दर्शकाः साम्प्रतिके अन्यस्मिन् परं विश्वसंस्कृतसम्मेलनक्रमे तत्र मैंगलूरुनगरे एव सम्प्राप्तः अस्मदीयः वार्ताहरः नारायणदत्तः सम्भाषितवान् स्वदेशे विदेशेषु च संस्कृताध्यापनरतेन नेपालदेशवास्तव्येन प्रोफेसर काशीनाथः न्यौपाने इत्येतेन सह। आम्, तर्हि संस्कृतस्थितिविषये द्वयोः सद्यस्कं संवादं श्रोतुं द्रष्टुं च चलामः साम्प्रतं साक्षात्कारक्रमं प्रति। प्रिय दर्शकाः नमस्कारः। अद्य वयं मंगलूरुनगरस्य श्रीनिवास विश्वविद्यालयस्य परिसरे स्मः, यत्र देशविदेशतः विद्वांसः समागताः। त्रिदिवसीयं सम्मेलनं संस्कृतसम्मेलनं विश्वसंस्कृतसम्मेलनं वस्तुतः तत्र विश्वसंस्कृतसम्मेलनम् अन्वर्थयन्तः ये विद्वांसः आगताः तेषु मूर्धन्यः अस्ति नेपालदेशवास्तव्यः प्रोफेसर काशीनाथ न्यूपोने वर्यः। महोदय, भवतां पूर्वत्र तु स्वागतम् अहं करोमि स्वीये वार्तावली कार्यक्रमे। धन्यवादः, महान् आनन्दः। तत्र अत्र आगमनेन वयमपि धन्यः। अत्र भवन्तः वार्तावलीम् उक्तवन्तः, वार्तावलीं गृहीत्वा अपि वयं समुत्सुकाः स्मः। मम प्रथमः प्रश्नः अस्ति यत् नेपालदेशे संस्कृतस्य स्थितिः कीदृशी अस्ति, नाम छात्राणां संख्या कियती अस्ति, अथ अनुसन्धानक्षेत्रे शोधक्षेत्रे संस्कृतस्य नाम संस्थाः कियत्यः सन्ति, तत्र अध्यापकाः प्राध्यापकाः नाम समेत्य सर्वां व्यवस्थां संस्कृतपराम् अहं ज्ञातुकामः। धन्यवादः। अयं प्रश्नः अत्यन्तं समीचीनः। वस्तुतः नेपाले अनेके जना संस्कृतं पठन्ति, जानन्ति च। नेपाली भाषा अपि संस्कृत मूला एव वर्तते। अतः एव ये नेपाली जनाः सन्ति, ये नेपाली भाषां वदन्ति, ते प्रायः संस्कृतं जानन्ति एव इति वयं चिन्तयामः। यद्यपि वक्तुं न जानीयुः, उच्चारयितुं न शक्नुयुः, तथापि ते जानन्ति। पुनश्च प्रत्यहं नेपालजनानां गृहेषु यत्किमपि कर्म विधीयते तत्रापि संस्कृतस्य प्रवेशः अस्ति एव। प्रतिदिनं सङ्कल्पं नेपालीयाः कुर्वन्ति। अद्यापि आर्यावर्ते, भारतवर्षे, भरतखण्डे, जम्बूद्वीपे, नेपालदेशे इत्यादि ते उच्चारयन्ति। एतत् सर्वं भारतवर्षस्य एव वैभवं वर्तते। पुनश्च संस्कृतविषये भवद्भिः प्रश्नः विहितः। संस्कृतं पाठयितुं तत्र अनेके विद्यालयाः सन्ति, अनेकानि गुरुकुलानि सन्ति। पुनश्च तत्र नेपाले विश्वविद्यालयोपि अस्ति, संस्कृतविश्वविद्यालयः। तत्र प्रायशः 5,000 विद्यार्थिनः पठन्ति। प्रायः 700 अध्यापकाः सन्ति, कर्मचारिणः सन्ति। देशस्य पूर्वभागादारभ्य पश्चिमभागपर्यन्तं संस्थानानि सन्ति। गुरुकुलानां संख्याम् अहं यथार्थतया वक्तुं न शक्नोमि, परन्तु 100 गुरुकुलविद्यालयाः सन्ति। पुनश्च नेपाले जनाः स्निह्यन्ति संस्कृतं, ततोपि अधिकं सर्वकारः अपि द्रव्यं ददाति संस्कृतविश्वविद्यालयं चालयितुमपि। यतोहि नेपालः लघुराज्यं, तथापि जनाः संस्कृतं प्रति श्रद्धावन्तः सन्ति। एतदेव अहं वक्तुं समर्थः यत् नेपाले संस्कृतस्य स्थानम् अत्यन्तं महत्त्वपूर्णम् अस्ति। भवान् तत्र नाम विदेशेषु अपि संस्कृतं प्रवर्धयन् अस्ति इति यथा अहं ज्ञातवान्। वस्तुतः चीनदेशे, तैवानदेशे अथवा अन्य देशेषु कथमिव संस्कृतं नाम गत्वा सेवते भवान्? वस्तुतः संसारम् इदानीं जनाः संस्कृतं पठितुम् इच्छन्ति। तत्रापि वैदेशिकाः संस्कृतविषये शृण्वन्ति, किमपि पठन्ति, परन्तु ते उच्चारयितुं न शक्नुवन्ति। सामान्यतया विद्वांसः गच्छन्ति, पाठयन्ति, यथा स्वविषयं स्थापयन्ति, नोच्चारयन्ति तान्। अतः एव मया विचारितं बहुपूर्वस्मात् यत् यदि वैदेशिकाः संस्कृतम् उच्चारयितुं न शक्नुवन्ति तत्तु अध्यापनस्य महत्त्वं तत्र नास्ति इति कृत्वा मया भिन्नतया कक्ष्याः प्रारब्धाः। यदि वैदेशिकाः भवन्ति साक्षात् अहं तान् पाठयामि, उच्चारयामि, पुनश्च श्लोकानाम् उच्चारणं, छन्दसाम् उच्चारणम् अहं शिक्षयामि। अनेन कर्मणा वैदेशिकाः ते पातालदेशीयाः नाम अमेरिकादेशीयाः, चीनदेशीयाः वा भवेयुः, जापानदेशीयाः वा भवेयुः, अन्ये या अथवा यूरोप महादेशस्य
विद्यार्थिनः भवेयुः प्रायः सर्वे सम्यक्तया संस्कृतम् उच्चारयन्ति। तदर्थं पश्चात् केचन वैदेशिकाः उक्तवन्तः भवान् यथा पाठयति तादृशम् उच्चारणं यत्र भवेत् तादृशं वेब्सैट् भवेत् इति उक्तवन्तः। अतएव मया मम एकं वेब्सैट् अपि अस्ति यत्र बोधिश्वर.com www.bodhishwara.com इति अस्ति। अत्र बौद्धग्रन्थाः प्रायः 20 ग्रन्थाः ऑडियो रिकॉर्डिंग स्थापिताः सन्ति। सङ्गीतम् अपि तत्र वर्तते। प्रायशः संसारे अनेके जनाः इदानीं तत्सर्वं शृण्वन्ति। तत् श्रुत्वा अनेके विद्यार्थिनः पठितुम् इदानीम् अपि नेपालम् आगच्छन्ति। अहं स्मरामि तत्र चीनदेशे वस्तुतः जनाः चिन्तयन्ति पुनश्च भारते का दृष्टिः वर्तते चीनदेशस्य या स्थितिः अत्र वर्ण्यते तत्र भिन्ना अस्ति अन्तः। जनाः भारतं स्नेहन्ति। हाइब्रिड संस्कृतं मिश्रितम् अथवा शुद्धं संस्कृतं किम् अस्ति ते न जानन्ति। ते एतत् जानन्ति संस्कृतं पठनीयम् एतदेव जानन्ति। ताइवान देशस्य एकः विश्वविद्यालयः अस्ति ताइवान नेशनल यूनिवर्सिटी। तस्मिन् विश्वविद्यालये अहम् एकमासं यावत् पाठितवान्। अन्तिमे दिने तत्र त्यो कुलपति महोदय मां भोजयितुम् आहूतवान्। अहं तत्र अगमं सायङ्काले। स संस्कृतस्य विद्यार्थी आसीत्। अतएव स भगवद्गीतां उपनिषदां मन्त्रांश्च श्रोतुम् इच्छति स्म। मया केचन श्लोकाः श्राविताः भगवद्गीताया, अन्ये अपि श्लोकाः श्राविताः। स सम्यक्तया श्रुतवान्। पश्चात् मया स पृष्टः भवान् किमर्थम् एतत् सर्वं श्रोतुम् इच्छति। स उक्तवान् अहं तु संस्कृतस्य विद्यार्थी अस्मि, मया संस्कृतम् अधीतम् अस्ति, अहं संस्कृतं पठितवान् अस्मि इति स उक्तवान्। ततः परम् अद्यापि अहं चिन्तयामि भारते तादृशं स्थानं स्यात् यत्र सर्वे वैदेशिकाः सहजतया सरलतया आगत्य संस्कृतम् अध्येतुं शक्नुयुः। तथा अहं वक्तुं शक्नोमि इदानीम्। अन्तिमः प्रश्नः मम यत् नाम वैश्विकं संस्कृतं सम्मेलनं तु अत्र आयोज्यते एव श्रीनिवास विश्वविद्यालये। परं नाम अग्रिमेव वर्षे वैश्विकसंस्कृतसम्मेलनं विश्वसंस्कृतसम्मेलनं यत् वस्तुतः परम्पराश्रितमस्ति मुख्यतः तत् नेपालदेशे नाम आयोज्यमानमस्ति। तर्हि नाम तत्र काः सज्जाः जायन्ते यतोहि भवान् तत्र नेपालदेशे एव वसति। तर्हि तत्रत्या का सज्जता अस्ति नाम कथं कार्यम् अन्येभ्यः संस्कृतसम्मेलनेभ्यः विश्वसंस्कृतसम्मेलनेभ्यः पृथग्भूतं स्यात्। यतोहि नाम पृथग् या नाम इदानीमेव जातम् ऑस्ट्रेलियादेशे सम्मेलनं तत्तु अध्यन्तर्जालमेव जातं नाम तस्य स्वारस्यमेव अपगतं। महान् प्रश्नः। वस्तुतः विश्वसंस्कृतसम्मेलनं नेपाले भविष्यति आगामिनि वर्षे एव डिसेम्बर मासे। अस्य वर्षस्य डिसेम्बर मासे न आगामी वर्षस्य डिसेम्बर मासे अन्तिमे भविष्यति। तस्य संयोजक अहमेव अस्मि सौभाग्येन। तत्र अनेके जनाः आगमिष्यन्ति। इदानीं विश्वस्मात् जनाः आगन्तुम् इच्छन्ति स्म यतोहि कोरोना कारणात् इदानीं सर्वमपि एतावत् कालम् अवरुद्धम् आसीत्। इदानीं तु कोरोना अपि गता, जनाः तत्र आगन्तुम् इच्छन्ति। तत्र अहं चिन्तयामि प्राय भारतादेव सहस्राधिका जनाः गमिष्यन्ति। यतोहि केनडा देशे यदा वयं तत्र सम्मेलनार्थं वैंकूवर नगरे स्म तस्मिन् काले भारतात् 1,000 जनाः गन्तुम् आवेदितवन्तः, परन्तु तत्र 70 जनाः एव गताः। तैः न प्राप्तं आज्ञापत्रं। नेपालादपि तथैव बहवः आवेदितवन्तः, केचन एव गताः। परन्तु अत्र नेपालं गन्तुं भारतस्य कृते आज्ञापत्रस्य आवश्यकता नास्ति। पुनश्च ये वैदेशिका आगन्तुम् इच्छन्ति तदर्थं नेपाल सर्वकारः सर्वदा तान् आनेतुं तेषां स्वागताय सन्नद्धः अस्ति। तेषां कृते अपि आज्ञापत्रस्य काठिन्यं नास्ति। यथा यूरोपजनाः, अमेरिकाजनाः, चीनजनाः यदा ते आगच्छन्ति तत्रैव आज्ञापत्रं प्राप्नुवन्ति। तथा गृहीत्वा आगमनस्य आवश्यकता अपि नास्ति। पुनश्च नेपाले यादृशी स्थितिः विद्यते। हिमालयाः सन्ति, पर्वताः सन्ति, नद्यः सन्ति। भगवती गण्डकी तत्रैव प्रवहति यत्र शालिग्रामशिलाः लभ्यन्ते। भगवान् पशुपति तत्रैव, जानकी तत्रैव, बुद्धस्य जन्मभूमि तत्रैव। एवं सर्वं विलोक्य यत् कथयितुं शक्यते प्रायशः 2,000 जनाः तत्र आगच्छेयुः। वयं इदानीं सम्यक्तया तस्य कर्मणः कृते संलग्नाः स्मः।
अहं चिन्तयामि भगवन्तं च प्रार्थये सम्यक्तया तत् सम्मेलनं भवतु इति। अस्तु, वयमपि प्रमुदितमानसाः सर्वं तथ्यं ज्ञायं तावत् वार्तावली दर्शकाः अपि ये सन्ति तेपि नाम विशेषतः चमत्कृताः भवेयुः। भवादृशाः अपि संस्कृतपण्डिताः नेपालदेशे सन्ति इति तावत् भवन्तः अत्र अस्मिन् कार्यक्रमे वार्तावली कार्यक्रमे स्वीयाम् उपस्थितिम् अत्र नाम उपस्थापितवन्तः नाम तर्हि तदर्थम् अहं भवत्कृते बहुशः धन्यवादान् विज्ञापयामि महोदय। नमो नमः। ममापि धन्यवादः। नमो नमः। ममापि धन्यवादः। नमो नमः। लते एतादृशानां विदुषां ज्ञानबलेन नूनम् एव सम्प्रेरिताः भवामः वयम्। दर्शकाः, कार्यक्रमस्य विषये भवतां प्रतिक्रियाः अस्मासु नवाचाराय इतोपि उत्साहं प्रवर्धयन्ति। अतः कार्यक्रमः भवतां कृते कथमिव प्रियङ्करः संसिद्धः इति अवश्यं बोधयन्तु। तदर्थं च अस्माकम् अधोलिखितं ईमेल सङ्केतं सन्धारयन्तु। लते, कार्यक्रमः साम्प्रतं समाप्तिकालं संसूचयति। समाप्तिघोषणायाः प्राक् परं गतसाप्ताहिकं स्पर्धागीतं स्मारयामः। दर्शकाः, पाक्षिकं स्पर्धागीतमस्ति बन्दिनी चलचित्रगतम् एतत्। गीतस्य एतस्य यथानूदितं समग्रमपि भागं दिनद्वयाभ्यन्तरे अवश्यं प्रेषयन्तु। तदनु अग्रिमे सप्ताहे विजेतृनाम घोषणा करिष्यते। इदानीं वार्तावली समूहम् अनुज्ञापयन्तु। आगामि सप्ताहे अभिनवाङ्केन सह पुनः उपस्थास्यामः। तावत् सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। नमो नमः। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। सीतायाः पतये नमः। सीतायाः पतये नमः। सीतायाः पतये नमः। अच्युतानन्द गोविन्द नमोच्चारणभेषजात् नश्यन्ति सकलारोगाः सत्यं सत्यं वदाम्यहम्। सत्यं सत्यं वदाम्यहम्। सत्यं सत्यं वदाम्यहम्।